इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। मध्यप्रदेशस्य मुख्यमन्त्रित्वेन वरिष्ठभाजपेतिदलनेत्रा मोहन यादवेन छत्तीसगढ़राज्ये च विष्णुदेव साय इत्यनेन राज्यस्य मुख्यमन्त्रित्वेन शपथग्रहणं कृतम्। अस्य वर्षस्य केन्द्रीय वस्तुसेवाकरस्य द्वितीयशोधनात्मकं विधेयकम् अद्य लोकसभायां प्रस्तुतम्। केन्द्रप्रशासनेन भारत नेट इत्यन्तर्गतं देशस्य 2 लक्षाधिकेषु ग्रामपञ्चायतेषु ऑप्टिकल फाइबर इत्याख्यस्य सम्पर्कतन्त्रस्य उपलब्धता कारितास्ति इति केन्द्रीयमन्त्रिणा अश्विनी वैष्णवेन प्रोक्तम्। उत्तराखण्डे कश्मीरे च उच्चक्षेत्रेषु जातेन हिमपातेन क्षेत्रस्य अनेक भागेषु शैत्यम् अभिवर्धितम्। अमेरिकायाः रक्षाप्रभागस्य वार्तासचिवेन जनरल पैट राइडर इत्यनेन उक्तं यत् अमेरिकादेशेन वर्षेऽस्मिन् भारतेन सह स्वस्य रक्षासम्बन्धानां सुदृढीकरणे पर्याप्ता प्रगतिः कृतास्ति। अपि च गाजा हमासयोः मध्ये जायमानं युद्धम् अधिकृत्य संयुक्तराष्ट्रमहासभायाः आपातसत्रे संघर्षविरामप्रस्तावो पारितः। अथ वार्ताः विस्तरेण। मध्यप्रदेशस्य मुख्यमन्त्रित्वेन वरिष्ठभाजपेतिदलनेत्रा मोहन यादवेन अद्य पदगोपनीयतयोः शपथग्रहणं कृतम्। राज्यपालेन मंगूभाई पटेलेन च राज्यस्य राजधान्यां मोतीलाल नेहरू क्रीडाङ्गणे मुख्यमन्त्रिणे श्री यादवाय, उपमुख्यमन्त्रिणे राजेन्द्र शुक्लाय, जगदीश देवड़ा इत्यस्मै च पदगोपनीयतयोः शपथं ग्राहितम्। समारोहेऽस्मिन् प्रधानमन्त्री नरेन्द्र मोदी, केन्द्रीय गृहमन्त्री अमित शाह, भाजपेतिदलाध्यक्षः जगत्प्रकाश नड्डा सहित अनेके नेतारः, भाजपा शासित राज्यानां मुख्यमन्त्रिणः, केन्द्रीयमन्त्रिणश्च उपस्थिताः आसन्। तथैव छत्तीसगढ़राज्येपि विष्णुदेव साय इत्यनेन राज्यस्य मुख्यमन्त्रित्वेन शपथग्रहणं कृतम्। कार्यक्रमोऽयं रायपुरस्थे विज्ञानमहाविद्यालयस्य प्राङ्गणे समनुष्ठितः, यत्र राज्यस्य राज्यपालेन विष्णुभूषण हरिचन्दनेन शपथग्रहणं कारितम्। कार्यक्रमेऽस्मिन्नपि नैके वरिष्ठाः नेतारः, प्रधानमन्त्री, गृहमन्त्री, नैकेषां राज्यानां मुख्यमन्त्रिणश्च समुपस्थिताः अभवन्। अस्य वर्षस्य केन्द्रीय वस्तुसेवाकरस्य द्वितीयशोधनात्मकं विधेयकम् अद्य लोकसभायां प्रस्तुतम्। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारामन् इत्यनया विधेयकं प्रस्तुतम्, यस्य उद्देश्यमस्ति वस्तुसेवाकर 17-2000 संशोधनकरणमिति। मन्त्रिणा लोकसभायाम् अनन्तिम कर संग्रह विधेयकं 23-2000 प्रस्तुतम्। केन्द्रप्रशासनेन भारत नेट इत्यन्तर्गतं देशस्य 2 लक्षाधिकेषु ग्रामपञ्चायतेषु ऑप्टिकल फाइबर इत्याख्यस्य सम्पर्कतन्त्रस्य उपलब्धता कारितास्ति। अद्य लोकसभायां प्रश्नकालावसरे पूरकप्रश्नस्य उत्तरं ददन् सूचना प्रौद्योगिकी मन्त्री अश्विनी वैष्णवः उक्तवान् यत् प्रशासनं तेषु क्षेत्रेषु अपि 4G इत्याख्याः आन्तर्जालिकव्यवस्थायाः कार्यं करोति यत्र एषा व्यवस्था नासीत्। उत्तराखण्डे उच्चक्षेत्रेषु जातेन हिमपातेन कश्मीरक्षेत्रे च अनेकभागेषु शैत्यम् अभिवर्धितम्। चमोली जनपदस्य बद्रीनाथ, हेमकुंड साहिब, औली, जोशीमठ क्षेत्रे च उत्तरकाशी जनपदस्य हार्शिल गंगोत्री क्षेत्रयोः हिमपातस्य सूचना सम्प्राप्ता। कुमाऊं संभागस्य बागेश्वर जनपदे उच्चक्षेत्रेषु अपि हिमपातः सञ्जातः। हिमपातानन्तरं राज्यस्य पर्वतीयक्षेत्रेषु पर्यटकानाम् आगमनं संवर्धितमस्ति। ऋतुविज्ञान विभागेन आगामिषु दिनेषु राज्ये सामान्य ऋतोः अनुमानं व्यक्तीकृतमस्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति।
अमेरिकायाः रक्षाप्रभागस्य वार्तासचिवेन जनरल पैट राइडर इत्यनेन उक्तं यत् अमेरिकादेशेन वर्षेऽस्मिन् भारतेन सह स्वस्य रक्षासम्बन्धानां सुदृढीकरणे पर्याप्ता प्रगतिः कृतास्ति। वाशिंग्टन इत्यत्र वार्ताहरान् सम्बोधयन् तेनोक्तं यत् रक्षाविभागः 24-2000 सैन्यात् सैन्यसम्बन्धेषु इतोप्यधिका प्रगतिः करिष्यतीति आशास्यते। गाजा हमासयोः मध्ये जायमानं युद्धम् अधिकृत्य संयुक्तराष्ट्रमहासभायाः आपातसत्रे संघर्षविरामप्रस्तावः पारितः जातः। भारतं ह्यः पश्चिम एशिया प्रकरणम् अधिकृत्य संयुक्तराष्ट्रमहासभायाः आपातसत्रे संघर्षविरामप्रस्तावस्य पक्षे मतदानम् अकरोत्। अस्मिन् प्रस्तावे इस्राएल हमासयोः मध्ये जायमाने युद्धे मानवीय आधारे यथाशीघ्रं संघर्षविरामस्य क्रियान्वयनं सर्वेषां युद्धबन्धकानां मुक्तिं च प्रस्तावितमस्ति। 93% सदस्यानां महासभया स्वकीये विशिष्टसत्रे मिश्रदेशेन प्रस्तुतः प्रस्तावः स्वीकृतः। 53% देशाः प्रस्तावस्य पक्षे, अपरत्र अमेरिका, इस्राएल, ऑस्ट्रेलिया देशैः सह 10 देशाः विपक्षे मतदानम् अकुर्वन्। अर्जेंटीना, यूक्रेन, जर्मनी देशैः सह 23 देशाः मतदानप्रक्रियायाः बहिर्भूताः। संयुक्तराष्ट्रे भारतस्य स्थायीप्रतिनिधिः रुचिरा कम्बोज प्रोक्तवती यत् भारतं वर्तमानिकसमस्याः समाधातुम् अन्ताराष्ट्रियसमुदायस्य ऐक्यम् अभिसंशति। देशेन आतङ्किप्रहारात् संसद्भवनं संरक्षितुं स्वकीयप्राणाहुतिप्रदातृभ्यः हुतात्मभ्यः अद्य श्रद्धाञ्जलिः समर्प्यते। आतङ्किप्रहारस्य प्रतिकारं कुर्वद्भ्यः नवसुरक्षाकर्मिभ्यः श्रद्धाञ्जलिं प्रयच्छन्ती राष्ट्रपतिः द्रौपदी मुर्मू वर्या एकस्मिन् सार्वजनिकसन्देशपटले प्रोक्तवती यत् देशः सर्वदैव एतेषां ऋणं वक्ष्यति, अपि च तेषां बलिदानं निरर्थकं न भविष्यति। राष्ट्रपतिवर्यया सर्वविध आतङ्कगतिविधयः समूलं समाप्तुं सङ्कल्पस्वीकरणाय सर्वे सम्प्रार्थिताः। प्रधानमन्त्री नरेन्द्र मोदी सुरक्षाकर्मिभ्यः श्रद्धाञ्जलिं प्रयच्छत्। प्रोक्तवान् च यत् देशः तेषां साहसबलिदाने सदैव स्मारं करिष्यति। रक्षामन्त्री राजनाथ सिंहः प्रावोचत् यत् राष्ट्रं सुरक्षाकर्मिणाम् अद्भुतं साहसं, शौर्यं, सर्वोच्चबलिदानं च प्रति सर्वदैव कार्तज्ञभावं ज्ञापयिष्यति। संसदः द्वयोरेव सदनयोः अद्य हुतात्मभ्यः वीरेभ्यः श्रद्धाञ्जलिः समर्पितः। लोकसभायाः उपवेशनावधौ अध्यक्षः ओम बिड़ला सुरक्षाकर्मिणाम् अन्य हुतात्मनां च पराक्रमं प्रणम्य आतङ्कवादं विरुध्य संघर्षप्रतिबद्धतां पुनरुच्चारितवान्। द्वयोरेव सदनयोः हुतात्मनां सम्मानाय मौनं सन्धारितमासीत्। देशस्य पूर्वोत्तरराज्येषु विगतेषु 9 वर्षेषु व्यापकविकासः अभवत्। केन्द्रस्य नरेन्द्र मोदी सर्वकारः अस्मिन् क्षेत्रे सम्पर्क आधारभूत संरचना सौविध्यानि प्रवर्धितुं, शान्तिं संस्थापयितुं च विशिष्टध्यानं प्रयच्छति। केन्द्रीय मंत्री सर्वानंद सोनोवालः अद्य नवदिल्ल्यां संवाददातृभिः सह जाते संवादे प्रोक्तवान् यत् पूर्वोत्तरक्षेत्राय विकासनीतीनां सुनिश्चयीकरणस्य समये अत्रत्य संस्कृति, गरिमा, इतिहासेषु च ध्यानं प्रदत्तमस्ति। सः प्रोक्तवान् यत् प्रधानमन्त्री नरेन्द्र मोदी न्यूनातिन्यूनं 64 वारं पूर्वोत्तरस्य यात्रां विहितवान्, या एतत् क्षेत्रं प्रति तस्य समर्पणं दर्शयति। श्री सोनोवालः प्रोक्तवान् यत् विगतेषु केषुचित् वर्षेषु पूर्वोत्तरक्षेत्रे मार्ग, रेलयात्रा, वायुमार्गयात्रा, जलमार्ग प्रभृतीनां क्षेत्राणाम् आधारभूत संरचनायाः विकासः सञ्जातोऽस्ति। अद्य द्वौ अज्ञातजनौ लोकसभायाः दर्शकदीर्घातः स्वेच्छया सदनम् आपतितौ, येन लोकसभायां कोलाहलेन सह सम्मर्दात्मिकी स्थितिः सञ्जाता। तदनन्तरं सदनं च स्थगितम्। घटनेयं तदा जाता यदा सदने शून्यकालः जायमानः आसीत्। संसदः बहिः वार्ताहरैः सह सम्भाषयन् भाजपेति दलस्य सांसदः राजेन्द्र अग्रवालः उक्तवान् यत् उभावपि जनौ आरक्षिभिः निगडितौ इति वार्ताः।